ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तं तोटकं वार्तिककारवन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपार करुणा सिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। मौनो व्याख्या प्रकटितः परब्रह्म तत्त्वं युवानम् वर्षिष्ठान्ते वसदृशि गणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे।
मौनं व्याख्या प्रकटित ब्रह्म तत्त्वं युवानं वसिष्ठान्ते वसिष्ठान्तेव सदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा राममुदितवदनं दक्षिणामूर्तिमीडे। वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षं नमामि। वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः। निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरेवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम्
तस्मै श्री गुरुमूर्तये गुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये गतवर्गेषु प्रथमश्लोकस्य चर्चा टीका सहितम् अस्माभिः विस्तारेण कृता। पूर्वश्लोके इत्युक्ते प्रथमश्लोके वयं दृष्टवन्तः यत् किं सत्यं किं च मिथ्या, सत्यवस्तु किं मिथ्या किम् इति विचारेण ज्ञातवन्तः। विचारः करणीयः, अतः ब्रह्म जिज्ञासा इति जिज्ञासा कर्तव्या इति ब्रह्मसूत्रस्य प्रथमसूत्रम्। विचारेण ज्ञातवन्तः किं सत्यं किं मिथ्या इति। पञ्चदश्यामपि अस्माभिः दृष्टवन्तः चित्तदीपप्रकरणे सदा विचारयेत् तस्मात् जगज्जीवपरात्मनः जीवभाव जगद्भावभादे स्वात्मा एव अवशिष्यते इति विचारयेत्, सदा विचारयेत्। जीवभावं विचारयेत्, जगद्भावं विचारयेत्। तेन किं प्रयोजनं? जीवभावबाधः जगद्भावबाधः, तेन जीवभाव जगद्भावबाधे आत्मा एव अवशिष्यते। तदेव विचारस्य प्रयोजनम्। प्रथमश्लोके दर्शितः यत् आत्मा एकमेव द्वितीयम् इति सत्यत्वेन आत्मतत्त्वं, मिथ्यात्वेन मिथ्याभूतम् इदं विश्वं दर्शितम् अस्ति गतश्लोके, पूर्वश्लोके। मिथ्या का इति पृच्छेत्, का मिथ्या? यत् किमपि अन्यस्मिन् आश्रितं भवति तत् मिथ्या। अन्यस्मिन् वस्तुनि यत् आश्रितं भवति तत् मिथ्या। यथा सर्पः अस्ति, कुत्र अस्ति? रज्जौ।
अतः तत्र रज्जुः एव अस्ति, किन्तु सर्पकल्पना कृता। अतः किन्तु सर्पः सर्पस्य सर्पः अन्यस्मिन् रज्जौ आश्रितं भवति, अतः सर्पः मिथ्या। अथवा अन्य उदाहरणं पश्यतु। घटः मृत्। घटस्य कारणं मृत्। मृत् विना घटस्य भावः नास्ति। घटः स्वतः न भवति। घटस्य आश्रयः मृत् भवति। आश्रयं मृत् भवति, अन्यस्मिन् आश्रितं भवति घटः, अतः घटः मिथ्या इति। मिथ्या का इति विविच्य ज्ञातुं शक्यते। मिथ्या मिथ्या अस्ति। इदं जगत् मिथ्या। किं मिथ्या? इदं जगत् मिथ्या। मिथ्या पदार्थस्य किं निराकर्तुं शक्नुमः? न। असद्रूपेण असत् नासतो विद्यते भावः, न भाव विद्यते सतः। असत् तत् इत्युक्ते तत्र मिथ्या। असद्रूपेण वर्तमान मिथ्या। मिथ्या पदार्थस्य निराकर्तुं न शक्नुमः। किमर्थं न शक्नुमः? तत्तु शशशृङ्गवत् अत्यन्त अभावरूपेण न तिष्ठति। शशशृङ्गः अस्ति वा? नास्ति। अत्यन्त अभावः। अत्यन्त अभावः तुच्छम् इति। शशशृङ्गवत् अत्यन्त अभावरूपेण न तिष्ठति। अतः तद्वत् मिथ्या पदार्थस्य मिथ्या जगतः निराकर्तुं न शक्नुमः। इन्द्रियैः अयं प्रपञ्चः अनुभूयते। सद्रूपेण एव अनुभूयते। विद्यमानरूपेण एव इदं जगत् अनुभूयते, न तु असद्रूपेण। श्रोत्रं त्वक् चक्षु रसना घ्राण इत्यादि इन्द्रियैः अनुभवाः भवन्ति। असद्रूपेण अनुभूयते वा? न। तद्रूपेण विद्यमान रूपेण एव अनुभूयते। किन्तु एतद् मिथ्याभूत जगत् यदि इन्द्रियैः इदं जगत् तद्रूपेण अनुभूयते, सद्रूपेण अनुभूयते इन्द्रियैः, तदेव अस्माकम् अनुभवः। यत् इन्द्रियैः अनुभूयते तद् अस्माकं कृते सत्यवत् भाति। किन्तु विचारं कृत्वा ज्ञातुं शक्यते सर्वं नामरूपात्मकम् एव। विचारं कृत्वा अन्ते आत्मा एव अवशिष्यते इति। किन्तु अविद्यमान इत्युक्ते असद्रूपेण न तु प्रपञ्चः अनुभूयते। जगत् अस्ति। अविद्यमानस्य जगतः अनुभवः न भवति। जगत् अस्ति, तस्य एव अनुभवः भवति। अतः जगतः सत्यत्वम् अस्ति। किन्तु अत्र प्रश्नः उदेति, कियत् दूरं सत्यम् अस्ति मिथ्याभूत जगतः? कियत् दूरं सत्यम् अस्ति? How far the Jagat is real? We don't experience the non-existing Jagat.
If Jagat is really non-existing, then your experience cannot be. जगतः अतः जगतः सत्यत्वम् अस्ति किन्तु विद्याभूत जगतः कियद्दूरं सत्यम् अस्ति सत्यत्वम् अस्ति वन्द्यापुत्रस्य विषये वन्द्यापुत्रः वन्द्यापुत्रस्य विषये कोऽपि प्रश्नं न पृच्छति यत् सः वन्द्यापुत्रः कियत् सत्यः अस्ति इति कोऽपि प्रश्नः न पृच्छ्यते यदि केनापि प्रश्नः न पृच्छ्यते वन्द्यापुत्रः कुत्र पठति वन्द्यापुत्रः कुत्र खेलति वन्द्यापुत्रः किं किं खादन्ति वन्द्यापुत्रस्य वयः किम् इति तत्र प्रश्नः न उदेति एव अत्यन्त अभावात् वन्द्यायाः पुत्रः कुत्र अस्ति तस्य कृते कश्चन व्यवहारः न सम्भवति अतः विचारः अपि न क्रियते जिज्ञासा न कर्तव्या वन्द्यापुत्रस्य विषये अस्माभिः विचारः न कृतः न कर्तव्यस्य आवश्यकत्वं नास्ति अतः तो वन्द्यापुत्रस्य जिज्ञासा वन्द्यापुत्र जिज्ञासा कर्तव्या इति नास्ति तत्र जिज्ञासा कुत्र अस्ति अतः तत्र कापि समस्या नास्ति असद् एव अत्यन्त अभाव वन्द्यापुत्रस्य जिज्ञासा याः किमपि प्रयोजनं नास्ति तत्र विचारः अपि कर्तुं न शक्यते यत् अस्ति तस्य एव किन्तु तस्य अस्तित्वं स्वतः भवति वा इति एव विचारः कर्तव्यः वन्द्यापुत्रस्य विषये तत्र विचाराय वन्द्यापुत्रः न उपलब्धः यतः सः वन्द्यापुत्रः सर्वथा अविद्यमानः असत्येव अविद्यमानः एव एतत् असत् अस्ति इति न गृह्यते अतः एतेन ज्ञातुं शक्यते अस्माभिः सद्रूपेण विद्यमान वस्तुरूपेण वन्द्यापुत्रः न अवगम्यते अतः तस्य विचारः न आवश्यकः किन्तु यत् वस्तु प्रत्यक्षाय उपलब्धं भवति अथवा अनुभवाय उपलब्धं भवति तस्य एव विचारः सम्भवति तस्य विचारः अथवा जिज्ञासा तत्र आवश्यकः भवति मिथ्या इति यत् वस्तु भवति तत् सत् नास्ति असदपि नास्ति सद् अस्ति चेत् तस्य बाधः न भवति असत् चेत् न प्रसज्येत न प्रतीयेत क्षम्यतां प्रतीयेत अतः असत् सदसद्भ्याम् अनिर्वचनीयम् अतः एव अस्माभिः उक्तं मिथ्यावस्तु सदसतोः मध्यवर्ती वर्तते मिथ्या इस् इन् बिट्वीन् अतः विचारः करणीयः सत्वा असत्वा इति सच्चेत् न बाधेत असच्चेत् न प्रतीयेत अतः मिथ्या
वस्तु मध्यवर्ती सदसद्भ्यां मध्यवर्ती वर्तते। तस्मिन्नपि कश्चन द्विविधः विभागः अस्ति। पश्यतु, आत्मा अस्ति, आत्मा सर्वदा तिष्ठति एव। आत्मा अस्ति, अस्मिन् जगति यत्किमपि वस्तु वस्तु भवति, वस्तु भवान् गृह्णाति, उदाहरणार्थं भवान् गृह्णाति किमपि वस्तु, तत् अस्ति, विद्यते एव। तद् अस्ति एव, विद्यते एव। यदि भवान् इदं जगत् गृह्णाति तर्हि सः अस्ति, प्रकाशते। विश्वम् अस्ति, यत् विश्वम् अस्ति तत् भाति, विश्वं भाति। विश्वम् अस्ति, विश्वं भाति। अतः इदं विश्वं गृह्णाति भवान्। अहम् अस्मि, अहं भामि, अहम् अस्मि, अहं भामि। प्रपञ्चः अस्ति, प्रपञ्चः अस्ति, प्रपञ्चः भाति। प्रपञ्चः अस्ति, अहमपि अस्मि। किन्तु अत्र प्रश्नः उदेति, प्रपञ्चः स्वतः स्वतन्त्रया विद्यते वा? न। इदं जगत् स्वतन्त्रया न विद्यते। जगत् अस्ति, अहम् अस्मि, कः भेदः तयोः? इदं जगत् स्वतन्त्रतया न विद्यते, किन्तु अहम् आत्मा स्वतः एव अस्मि, अहं स्वयम् अस्मि। विश्वं भाति, अहं भामि, किन्तु विश्वं स्वयं न भाति। तस्य भासा सर्वमिदं विभाति इति यथा उक्तं मुण्डकोपनिषदि। तस्य भासा सर्वमिदं विभाति, किन्तु अहं भामि एव। अहं सर्वदा भामि, स्वयं भामि, सर्वदा भामि। अतः अहम् आत्मा स्वयं एव अस्मि, स्वयं भामि। विश्वम् अस्ति, विश्वं भाति, किन्तु न तु स्वयं, न तु स्वतः। स्वतः नास्ति, भाति च। स्वतः न प्रकाशते। स्वतः प्रकाशते वा? न प्रकाशते। अतः यस्य कस्यापि वस्तुनः विश्लेषणं विचारं क्रियते चेत्, यथा आकाशः, पृथिवी, वायु इत्यादयः। आकाशः स्वतः विद्यते वा? न। पृथिवी तदपि न। कस्यापि वस्तुनः स्वतः भावः नास्ति, न स्वतः प्रकाशते अपि। सर्वाणि वस्तूनि चैतन्य स्वरूपस्य आत्मनः उपस्थितिं सूचयन्ति। इत्युक्ते आकाशः अस्ति, आकाशः अस्ति इत्युक्ते ब्रह्म अस्ति, आत्मा अस्ति। आत्मा अस्ति, अतः आकाशः अस्ति। आत्मा अस्ति, अतः पृथिवी अस्ति। तस्माद् एतस्माद् आत्मनः आकाशः सम्भूतः। आकाशः तस्मात् एतस्मात् ब्रह्मणः सम्भूतः इत्युक्ते आकाशः कार्यः। ब्रह्मणः सम्भूतः आकाशः कार्यत्वात्। कारणं ब्रह्म सत्यं, चैतन्यम् आत्मा ब्रह्म सत्यं। कार्यत्वात् आकाशः मिथ्या। मिथ्यावस्तुनः
मिथ्यावस्तुनः स्वातन्त्र्यं नास्ति, मिथ्यावस्तुनः परतन्त्रम् इत्युक्ते आत्मा एव स्वतः अस्ति भाति। मिथ्या वस्तुनः मिथ्यावस्तु स्वयं स्वतन्त्रः स्वयं नास्ति, न भाति च। आकाशः अस्ति इति यदा आकाशः अस्ति इति वदामः, तत्र आकाशः आकाशः स्वतः न विद्यते। तत्र आकाशः अस्ति इत्युक्ते किम्? आत्मा अस्ति अतः आकाशः अस्ति। आकाशस्य अस्तित्वं कुतः आगतः? आकाशस्य अस्तित्वं तु आत्मनः। आत्मा अस्ति अतः आकाशः अस्ति। आकाशः अस्ति, आत्मा अस्ति अतः आकाशः अस्ति। आत्मा भाति अतः आकाशः भाति। आत्मानं विना आकाशस्य, पृथिव्याः, अग्नेः, वायोः अस्तित्वं भवति वा? न भवति। स्वतः न विद्यन्ते ते, स्वतः न प्रकाशन्ते अपि। एतेन ज्ञातुं शक्यते, तदेव तैत्तिरीय उपनिषदि अपि उक्तं, तस्मात् एतस्मात् आकाशः सम्भूतः, तस्मात् ब्रह्मणः, एतस्मात् आत्मनः, आत्मा एव ब्रह्म। आकाशः सम्भूतः, आकाशस्य जन्म भवति, क्रियते। आकाशः अतः कार्यत्वात् मिथ्या, कारणं ब्रह्म एव अस्ति। आकाशस्य अस्तित्वं तु ब्रह्मणः, आत्मनः। अतः सर्वाणि वस्तूनि जगति, यानि वस्तूनि अस्माभिः दृश्यन्ते, तानि अस्ति इति, तेन चैतन्यस्वरूप आत्मनः उपस्थितिम् एव सूचयन्ति। सर्वाणि वस्तूनि आत्मनः उपस्थितिं, सत्त्वं सूचयन्ति। Important to be understood. The existence of a thing in the world, what we perceive, is a proof of the existence of the independent Atma, Chaitanyam. Atma cannot be perceived because it is you. But how the Atma Brahma can be known? Because the vastus are there, objects are there. अन्वय व्यतिरेकाभ्यां वयं जानीमः किं तत् अन्वयं व्यतिरेकम्। सहभावं व्यतिरेकभावम्, अन्वय व्यतिरेक न्यायेन, अन्वय व्यतिरेकेन ज्ञातुं शक्यते किं सत्यं, किं कारणं, किं कार्यं। कारण अभावात् कार्यस्य अभावः। अन्वयम् इत्युक्ते किम्? एकं वस्तु भवति, यदा एकं वस्तु भवति तदा एव अन्य वस्तु भवति। यदि तद्वस्तु न भवति तर्हि अपरं वस्तु भवति, तिष्ठति। एतदेव अन्वयम्। उदाहरणं पश्यतु। यथा घटः अस्ति, मृत्तिका अस्ति। घटः न भवति, मृत्तिका नास्ति वा? न। घटः न भवति चेदपि मृत्तिका अस्ति एव, तिष्ठति एव। आचारम्भनं विकारो नामधेयं, मृत्तिकेत्येव सत्यम् इति श्रुति अनुसारं मृत्, तस्मिन् उदाहरणे मृत् सत्यं भवति। घटः नामरूपात्मकं मृत्, तत्तु नामरूपात्मकं मृत्।
तद्वतेव इदं जगत् कार्यं नामरूपात्मकं जगत् वाचारम्भनं विकारो नामधेयं कार्यमेव कारणं ब्रह्म ब्रह्म अस्ति जगत् अस्ति जगत् नास्ति ब्रह्म नास्ति वा न ब्रह्म अस्ति एव अन्वय व्यतिरेकाभ्यां सत्यमित्या किं सत्यं का मिथ्या इति ज्ञातुं शक्यते एतावत् विचारः कर्तव्यः अतः विचारेण विश्लेषेण अवगन्तुं शक्नोति यत् एकस्य सत्त्वे अपरस्य सत्त्वं यत् सत्त्वे यत् सत्यं यदभावे तदाभावः एकस्य सत्त्वे अपरस्य सत्त्वं भवति एकस्य असत्त्वे अपि अपरस्य सत्त्वम् इत्युक्ते यत् सर्वथा अस्ति तत् सत्यं वस्तु सत्यं तु कारणं भवति यत् न तु सर्वथा अस्ति किन्तु कार्यत्वेन भवति तद्वस्तु मिथ्या अतः एतैः विचारैः ज्ञातुं शक्यते आत्मा सत्यं तदन्यत् सर्वं मिथ्या आत्मा सत्यम् अनात्मा मिथ्या दृश्यमानमिदं जगत् अनात्मा अतः मिथ्या स्वतः न प्रकाशते भाति तस्य भासा विभाति अनुभाति द्रष्टा सत्यं दृश्यं मिथ्या द्रष्टा अस्ति दृश्य प्रपंचः अस्ति द्वयोः द्रष्टृ दृश्य प्रपंचयोः मध्ये कः सम्बन्धः तदेव प्रथमश्लोके उक्तं सत्यमिथ्या सम्बन्धः आत्मा सत्यः इदं जगत् मिथ्या तदर्थमेव उदाहरणद्वयम् उक्तं प्रथमश्लोके किं तत् एकं दर्पणनगरी प्रथम उदाहरणं दर्पणनगरी द्वितीय उदाहरणं स्वप्ननगरी स्वप्ने यथा निद्रया अतः उदाहरणद्वयेन आचार्यः शंकराचार्यः सूचितवान् यत् अस्माभिः अनुभूयमानः प्रपंचः जागृत प्रपंचः अस्माभिः अनुभूयमानः जागृत प्रपंचः अस्माभिः निद्रा समये अनुभूयमानः स्वप्न प्रपंचः द्वौ अपि अतीव सदृशौ भवतः जागृत प्रपंचः तथा स्वप्न प्रपंचः तयोः भेदः अस्ति वा एकं दर्पणनगरी अन्य उदाहरणं स्वप्ननगरी दर्पणनगरी जागृत अवस्थायां दृश्यते दर्पणनगरी स्वप्ननगरी स्वप्नावस्थायां जागृत अवस्थायाम् अनुभूयमानः प्रपंचः स्वप्नावस्थायां निद्रा समये अनुभूयमानः स्वप्न प्रपंचः द्वौ अतीव सदृशौ अतः एव उदाहरणद्वयेन आचार्यः सूचितवान् सर्वथा समानौ स्तः जागृत प्रपंचः स्वप्न प्रपंचः च जागृत प्रपंचस्य उत्पत्तिः कथं भवति इति तत्र एव प्रथमश्लोके प्रदर्शयित्वा जागृत प्रपंचः स्वप्न प्रपंचेन कथं सदृशः अतीव सदृशः भवति इति अपि आचार्यः
आचार्यः दर्शितवान्। उभौ अपि जागृत स्वप्न प्रपंचौ, जागृत प्रपंच स्वप्न प्रपंच उभौ अपि उभौ अपि एकया रीत्या एव उत्पद्येते। स्वप्न प्रपंचस्य उत्पत्तिः कथं भवति इति पूर्वमेव दृष्टवन्तः। स्वप्न प्रपंचः उत्पत्तिः अस्माकं मनसि, स्वप्न प्रपंचः अस्माकं मनसि एव वर्तते। कथं वर्तते? वासना रूपेण, संस्कार रूपेण वर्तते स्वप्न प्रपंचः। तदेव स्वप्नावस्थायाम् अस्माभिः अनुभूयते। स्वप्न प्रप स्वप्न प्रपंचे स्वप्न प्रपंचस्य कृते बाह्य जगतः किमपि वस्तु वयं न नयामः। तत्र स्वप्न प्रपंचः संस्कार रूपेण वर्तते। अतः बाह्य जगतः कोऽपि वस्तु न आवश्यकं भवति। स्वप्न प्रपंचः यत् अव्यक्त रूपेण यः स्वप्न प्रपंचः भवति तत्तु मत्तः अभिन्नः एव, अभिन्न रूपेण वर्तते। स्वप्न प्रपंचः केन सृष्टः? मया एव। कदा? स्वप्नावस्थायाम्। अतः स्वप्न प्रपंचस्य स्वप्न प्रपंच सृष्टिः मया एव कृतः। तदर्थं किमपि वस्तु मया बाह्य जगतः नीतं वा न। स्वप्न प्रपंचः मयि एव कृतः। अतः मत्तः न भिन्नः स्वप्न प्रपंचः, न भिन्नः। तत्तु कर्मणा प्रेरितः भवति स्वप्न प्रपंचः। यदा अनुकूल समयः आयाति तदा कर्मणा प्रेरितः स्वप्न प्रपंचः सृष्टः भवति मया। स्वप्न प्रपंचः, अतः स्वप्न प्रपंचः मया एव मम मनसि सृष्टः। तदेव बहिः प्रक्षिप्यते। तदेव अस्माभिः दृष्टं प्रथमश्लोके दृष्टः। मिथ्याभूतः स्वप्न प्रपंचः मया एव सृष्टः, मयि एव, किन्तु बहिः प्रक्षिप्तः भवति स्वप्न प्रपंचः। तेन अस्तित्वं प्राप्नोति। तेन अस्तित्वं, तत्र स्वप्न प्रपंचे देशः अपि अस्ति, कालः अपि अस्ति। अतः देशकालौ अपि अहं किं करोमि? प्रक्षिपामि। जाग्रत्कालीनः देशः अथवा कालः स्वप्न प्रपंचे उपयुज्यमानः न भवति। स्वप्न अवस्थायां स्वप्न देशः, स्वप्न कालः भवतः। देशकालौ स्वप्नस्य देशकालौ भिन्नौ एव भवतः। अतः एव स्वप्न प्रपंचे अस्माभिः एक निमिषमात्रे एव कुत्रापि गन्तुं शक्नोति। अस्माभिः कुत्रापि गन्तुं शक्यते स्वप्न अवस्थायां। जागृत अवस्थायामपि देशः अस्ति, कालः अस्ति, किन्तु निमिषमात्रेण कुत्रापि गन्तुं न शक्नोति जागृत अवस्थायां। किन्तु स्वप्नावस्थायां निमिषमात्रे एव कुत्रापि गन्तुं शक्यते। अतः देशकालो भिन्नौ भवतः स्वप्न अवस्थायाम्।
dream has got a different time and space. अतः स्वप्न अवस्थायां देशः कालः प्रपञ्चः इति त्रयम् एतत्त्रयं मया एव प्रक्षिप्यते। तत्र प्रक्षिप्य किं करोमि? अहं प्रविशामि, तदेवानुसृष्ट्य तदनुप्राविशत् यथा श्रुतिः वदति तद्वत् अहमेव स्वप्न प्रपञ्चं प्रविशामि, शरीरमपि गृह्णामि। स्वप्न अवस्थायां स्वप्नव्यवहारार्थं शरीरमपि गृह्णामि। यत् शरीरम् अस्ति स्वप्नावस्थायां तत् जाग्रत अवस्थायां मया प्रयोक्तुं शक्यते वा न? तत् स्वप्नदेहः भिन्नः, स्वप्नदेशः भिन्नः, स्वप्नकालः भिन्नः, सर्वं तत्र भिन्नाः भवन्ति। इन्द्रियाणि अपि सर्वं सृष्ट्वा अहं प्रविशामि, तादात्म्यं प्राप्नोमि। अत्र शङ्कराचार्य कथयति जाग्रत् प्रपञ्चः अपि तथा एव उत्पद्यते। यथा स्वप्न प्रपञ्चः उत्पद्यते तथा एव यत् जगत् अव्यक्तरूपेण वर्तते आसीत् पूर्वं तद् जगत् एव इदानीं व्यक्तरूपेण। इत्युक्ते एक स्वप्न प्रपञ्चः मनसि शक्त्यात्मना तिष्ठति, जागृत प्रपञ्चः तु मायायां शक्त्यात्मना तिष्ठति। Where was this swapna prapancha before? It is in a potential form which manifested in the swapna world, dream world. Similarly, this Jagat Prapancha also in a potential form where in Maya, Mayayam Shaktyatmana itukte potential. Ataha Mayayam Shaktyatmana tishtati. Sa Maya kutra asti? Mayi eva asti. Mayi itukte kaha Atma. Mayi Atmani eva. Mayi Brahmani eva. Sa Maya मयि एव ब्रह्मणि एव आसीत्। मयि एव आसीत् सा माया। यदा समयः आगच्छति इत्युक्ते समयः कर्मणा प्रेरितः भवति तदा भगवान् किं करोति? जीवानां कर्मानुसारम् इदं जगत् व्यक्तरूपेण भगवान् सृजति। मायायां सुप्तः अयं प्रपञ्चः भगवान् बहिः प्रक्षिप्यते। प्रक्षिप्य देशकालोऽपि तत्र आवश्यको भवतः तदर्थं भगवान् मायादेशकालप्रपञ्चान् प्रक्षिपति। तद्माया अतः माया किं करोति? माया सहित ब्रह्म इदं जगत् प्रक्षिपति, प्रविशति, तथा अनुभवति। यथा स्वप्नावस्थायां भवति तथा एव प्रक्षेपणं प्रवेशनम् अनुभवः। प्रक्षेपणं having projected, entering and experiencing. यथा स्वप्न प्रपञ्चः अस्माभिः सृष्टः भवति तथा एव भाग्य प्रपञ्चः, जागृत प्रपञ्चः ईश्वरेण मायाशक्त्या क्रियते, प्रक्षिप्तः भवति इदं जगत्। अतः इदं जगत् विशालं जगत् प्राङ् निर्विकल्पम्। प्राक् इत्युक्ते किं? पूर्वम्, उत्पत्तेः पूर्वं, सृष्टेः पूर्वम् इदं जगत्
दर्पण दृश्यमान नगरी इदं जगत् निर्विकल्पम् इत्युक्ते अव्यात्मकम् आसीत् अव्यात्मकम् अथवा शक्त्यात्मकम् इन पोटेंशियल फॉर्म प्रांग निर्विकल्पम् निर्विकल्पम् न तो विकल्पेन निर्विकल्पेन निर्विकल्पम् आसीत् बीजस्य अन्- अन्तः इव अंकुरः तद् उदाहरणं पश्यामः इदं जगत् जगदिदम् इदं जगत् प्राक् प्राक् इत्युक्ते उत्पत्तेः पूर्वम् उत्पत्तेः प्राक् प्राक् निर्विकल्पम् अव्यात्मकम् आसीत् इदं जगत् प्राक् सृष्टेः पूर्वं कुत्र आसीत् अव्यक्त रूपेण आसीत् निर्विकल्पम् आसीत् इदं जगत् तदेव तत् यदा तत् अव्यक्तम् आसीत् तदा तत् आत्मनः अभिन्नम् एव सदा एव सर्वत्र सर्वथा आत्मनः अभिन्नमेव इदं जगत् किन्तु तत्र प्राङ् निर्विकल्पं तत्र तस्याम् अवस्थायाम् अभिन्नम् आत्मनः अभिन्नम् आसीत् यथा अस्माकं स्वप्नप्रपञ्चः मत्तः अभिन्नः अस्ति तद्वत् एव अस्माकं स्वप्नप्रपञ्चः इदानीं कुत्र अस्ति कथम् अस्ति अभिन्नः अस्ति तदा एव ब्रह्मणा सह अभिन्नः इदं जगत् मायायां शक्त्यात्मना आसीत् अव्यक्तरूपेण आसीत् अथवा बीजरूपेण तत्र एव आसीत् शक्त्यात्मना अव्यक्तरूपेण पोटेंशियल फॉर्म आसीत् सा माया ब्रह्मणा सह अभिन्ना आसीत् वन विथ माया ब्रह्म माया इज वन विथ ब्रह्म तदर्थम् अत्र उदाहरणं दत्तं किम् उदाहरणं बीजस्यान्तरिवाङ्कुरो बीजस्य अन्तः अंकुरः इव विशालवृक्षः अस्ति इदानीं विशालः अधुना विशालः वृक्षः अस्ति विशालः वृक्षः अस्ति पूर्वं कुत्र आसीत् वृक्षः बीजरूपेण बीजे एव बीजे सूक्ष्म बीजे अव्यक्तरूप वृक्षः तु इदानीं विशालः बह्वयः शाखाः तत्र मूलानि अपि बहूनि एषः विशालवृक्षः अव्यक्तरूपेण सूक्ष्म बीजे आसीत् सः एव वृक्षः इदानीं बीजवृक्षः एव इदानीं विशालवृक्षः अभवत् सः एव वृक्षः यः वृक्षः अव्यक्तरूपेण बीजे आसीत् सूक्ष्मरूपेण बीजे आसीत् सः एव वृक्षः इदानीं विशालः स्थूलरूपेण भवति कथं जानाति बीजस्य अन्तः एव वृक्षः आसीत् यदा वयं बीजं भूमौ बीजं वपामः मुप्य तत्र जलमपि सिञ्चामः ततः एव बहिः आगच्छति अंकुरः यत्र बीजं उप्तं भवति तत्र तथा एव अंकुरः बहिः आगच्छति ततु पृथिव्याः एव अंकुरः न आगच्छति तत्र बीजम् आवश्यकं बीज यत्र बीजम् अस्ति बीजम् उप्तं भवति यस्यां पृथिव्यां ततः एव अंकुरः पृथिव्याः आगच्छति बीजं विना यदि जलसेचनं कुर्मः अंकुरः आगच्छति वा न आगच्छति सेचनस्य प्रयोजनं भवति यदा बीजं यत्र बीजम् अस्ति तत्रैव जलसेचनं कर्तव्यं ततः एव बीजात् अंकुरः भवति उत्पद्यते अतः वृक्षस्य कृते बीजम् आवश्यकं भवति
वृक्षः बीजरूपेण सूक्ष्मरूपेण वर्तते, बीजे एव अस्ति, अतः बीजः बीजम् आवश्यकं, तद् बीजम् एव, तस्मात् बीजात् एव यदा सेचनं कुर्मः प्रतिदिनं, ततः एव अंकुरः, प्रथमः अंकुरः भवति, तदनन्तरं विशालवृक्षः भवति। तथा एव अयं प्रपञ्चः, दृश्यमानः अयं प्रपञ्चः मायायां विद्यमानः आसीत्, मायायां विद्यमानः आसीत्। मयि जागृत पुरुषे अभिन्न रूपेण आसीत्। ततः परं किं भवति? माया कल्पित देश काल कलना, माया कल्पित देश काल कलना, माया कल्पित, कल्पित इत्युक्ते किं? कल्पित इत्युक्ते मिथ्यारूपेण प्रक्षिप्तम्, मिथ्यारूपेण प्रक्षिप्तम्। देश काल कलना, देश माया कल्पित, मायया मिथ्यारूपेण प्रक्षिप्तौ भवति, देशकालौ कल्पितं, मिथ्यारूपेण प्रक्षिप्तम्। इदं जगत् पूर्वं बीजरूपेण वर्तते, यथा अंकुरः बीजस्य अन्ते वर्तते, तद्वत् बीजरूपेण निर्विकल्पम् इदं जगत्। तज्जगत्येव मायया प्रक्षिप्तं, कल्पितम्। यदा मायया प्रक्षिप्तं कल्पितं भवति, देशकालकलना, देशकालकलना वैचित्र्यचित्रीकृतम्, देशकालकलना वैचित्र्यम् इत्युक्ते नानाविधं, बहुप्रकारकम् इत्यर्थः। लोके अस्माभिः दृश्यते किमपि वस्तु अन्य वस्तु सदृशं न भवति, वैचित्र्यम् अस्ति। वैचित्र्यं, बहूनि वस्तूनि, विचित्राणि वस्तूनि, वैचित्र्य वस्तु दृश्यते, अतः वैचित्र्यं, नानाविधं बहुप्रकारकं वस्तूनि भिन्नानि वस्तूनि जायन्ते, कल्प्यन्ते, प्रक्षिप्यन्ते। किन्तु आत्मनि भेदाः सन्ति वा? न, भेदाः तु वस्तुषु एव वर्तन्ते, आत्मनः भेदः नास्ति। सजातीय विजातीय स्वगत भेदाः न सन्ति आत्मनि, किन्तु मायया यत् जगत् प्रक्षिपति तस्मिन् सजातीय विजातीय स्वगत भेदाः विद्यते, तदेव उक्तम् अस्ति वैचित्र्य चित्रीकृतम् इति पदेन। वैचित्र्य भेदत्रय प्रयुक्तः प्रपञ्चः प्रक्षिप्यते। कलना, कलना इत्युक्ते सम्बन्धः, देशकाल कलना, देशकाल सम्बन्ध वैचित्र्य चित्रीकृतं सृष्टं, वैचित्र्य चित्रीकृतं, नाना वैचित्र्यम् इत्युक्ते बहुप्रकारकं, चित्रीकृतम् इत्युक्ते स्मर्तुं शक्यते। चित्रदीपप्रकरणे यदा चित्रं चित्रकारः पटे चित्रं रचयति, चित्रीकृतं धौतपटे यदा चित्रकारः चित्रं रचयति, तद्वत् मायया कल्पितम् इदं वैचित्र्यचित्रीकृतम्, दिस् ब्यूटिफुल कैनवास चित्रीकृतम्। यथा किमपि चित्रं यथा चित्रकारः चित्रपटे रचयति, तद्वत् अयं प्रपञ्चः चित्रवत् भवति,
चित्रवत् देशकाल आधारेण अहम् इदं जगत् चित्रीकृतं भवति। तत्र ज्ञातुं शक्यते यथा चित्रं चित्रपटं विना पृथक् न भवति, तद्वतेव अयं प्रपञ्चः चैतन्यस्वरूपं चित्रपटं विना पृथक् न वर्तते। चित्रपटं पृथक् तिष्ठति वा चित्रं विना चित्रं पृथक् तिष्ठति वा चित्रपटं विना न। चित्रपटस्य आधारः चित्रस्य आधारः चित्रपटः। आवासवस्त्रं पञ्चदश्यां कक्षायां दृष्टम्। आवासवस्त्रं चित्रम् अस्ति, कुत्र अस्ति? चित्रपटे। चित्रं स्वतः अस्ति वा न? चित्रपटे एव। चित्रपटः आधारः, तस्मिन् आधारे एव चित्रम् अस्ति। तद्वत् अयं प्रपञ्चः चैतन्यं विना पृथक् भवति वा न? अतः चैतन्यमेव चित्रपटः पटः, तस्मिन् एव इदं जगत् चित्रं वर्तते। वैचित्र्यचित्रीकृतं मायावीव विजृम्भयति। मायावी इत्युक्ते मायावी इव विजृम्भयति, विजृम्भणं प्रोजेक्ट्स मायावी इव। मायावी कः मायावी? ईश्वरः एव। माया तु प्रकृतिं विद्या, मायिनं तु महेश्वरम्। मायावी यथा ऐन्द्रजालिकः मेजिशियन् अस्ति किल, तद्वत् इदं जगत् विजृम्भयति, इस् प्रोजेक्टेड्। तस्मिन् विषये विस्तारेण आगामि कक्षायां पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः। धन्यवादः जी। धन्यवादः जी। धन्यवादः जी।